प्रियाः छात्राः संस्कृत EPG पाठशालायाम् अत्र भवतां समेषां स्वागतं व्याहरामि। अहं प्रभुनाथ द्विवेदी आचार्यचरः संस्कृतविभागस्य महात्मा गांधी काशी विद्यापीठं वाराणसी। अस्मिन् पाठ्यांशे भामहस्य यः काव्यालङ्कारग्रन्थः तस्य प्रथमपरिच्छेदस्य मध्यभागः पाठनीयो वर्तते। भवन्तः जानन्त्येव दर्शनात् वर्णनात् चाथ लोके ख्याता कविश्रुतिः। एवं कवेः महन् महत्त्वं वर्तते। कवि शब्दात् अण्यत् प्रत्यय कृते सति काव्यम् इति शब्दः व्युत्पद्यते। अनया व्युत्पत्त्या कवेः इदं काव्यम् अथवा कवेः कर्म इति काव्यम् इति निष्पद्यते। किन्तु अनया व्युत्पत्त्या काव्यलक्षणस्य यत् प्रयोजनं तत्तु न सिद्ध्यते। यतो हि कवेः इदं काव्यं कवेः कर्म काव्यम् इति तटस्थलक्षणं वर्तते, न तु स्वरूपलक्षणं। स्वरूपलक्षणं विना काव्यस्य किं स्वरूपं भवति इति सम्यक् अवधारितं न भवति। अतः स्वरूपलक्षणस्य महती आवश्यकता वर्तते। सुवितते काव्यशास्त्रे बहुभिः आचार्यैः काव्यस्य स्वरूपलक्षणं प्रतिपादितं। काव्यस्य प्रथमः आचार्यः काव्यशास्त्रस्य वस्तुतः प्रवर्तकः आचार्यभामहः काव्यलक्षणं प्रतिपादयति। तत्तु स्वरूपलक्षणं वर्तते। किमपि लक्षणं तदा एव संलक्षणं भवति यदा तत्र द्वौ दोषौ न भवतः। प्रथमो दोषः अव्याप्तिः, द्वितीयो दोषः अतिव्याप्ति च। अव्याप्ति अतिव्याप्ति विरहितः दोषरहितः यः काव्यस्य स्वरूपं विधत्ते तदेव काव्यस्य वस्तुतः सत्लक्षणं भवति। यतो हि भामहः काव्यशास्त्रस्य आद्य आचार्यः, अतः प्रथमतया तेन काव्यस्य लक्षणम् अस्मिन् काव्यालङ्कारग्रन्थे प्रस्तुतम्। कीदृशं तल्लक्षणं वर्तते इति वयं पश्यामः। अधुना अस्मिन् पाठ्यांशे भामहकृतं काव्यलक्षणं, काव्यस्य भेदाः, तदानीन्तनौ काव्यस्य द्वौ मार्गौ वैदर्भ गौडौ च विमर्शनीयो वर्तेते। आचार्य भामहो अत्यन्तं संक्षिप्तं काव्यलक्षणं प्रस्तौति। शब्दार्थौ सहितौ काव्यम् इति। शब्दश्च अर्थश्चेति शब्दार्थौ तौ सहितौ सहभावयुतौ काव्यम्। अभिप्रायस्तु न केवलं शब्दः काव्यं नापि केवलम् अर्थः काव्यं। द्वयोः सहभावः साहित्यं काव्यम्। एतत्तु भामह पक्षतः स्पष्टीकरणं। यतो हि स्थितस्य गतिश्चिन्तनीया। यदत्र प्रस्तुतं तदेव विचार्यते, किन्तु एतत् साधु न प्रतीयते। अत्र लक्षणे अतिव्याप्तिदोष आभासते। आचार्य देवेन्द्रनाथ शर्मा महोदयः स्वसंपादित काव्यालङ्कारग्रन्थे प्रकृतविषयं विमृशति। प्रायशो विद्वांसः शब्दार्थौ सहितौ काव्यम् इत्येतं भामहोक्तं काव्यलक्षणम् इति प्रस्तुवन्ति। किन्तु तत्र द्वे विसङ्गति। प्रथमा विसङ्गतिस्त्वत्र लक्षणे
काव्यस्य न कश्चित् व्यवच्छेदको धर्मो निर्दिष्टः। द्वितीया विसङ्गतिरियं यत् शब्दार्थयोः सहभावमात्रं काव्यम् इति स्वीकरणे वाचां समस्तं प्रपञ्चं काव्यमिति स्वीकरणं कर्तव्यम्। इयम् अतिव्याप्तिः असाधारणा। भामह सदृशाचार्येण स्वप्नेऽपि नैतादृशं स्खलनं कल्पनीयम्। अत एव अस्ति कश्चित् विशेषो अत्र। आचार्य शर्म महोदयो अस्याः विसङ्गतेः समाधानं प्रस्तौति। नेयं काचिद् विसङ्गतिः। वस्तुतस्तु शब्दार्थौ सहितौ काव्यम् इति वाक्यं पूर्वकथितयोः अलङ्कारवादिनां परस्परविरुद्धमतयोः समन्वयसाधकमेव, न तु काव्यस्वरूपप्रतिपादिकम्। यथा पूर्वमेव भामहेन प्रथमपरिच्छेदस्य 13, 14, 15 कारिकासु प्रदर्शितम् आलङ्कारिकानां परस्परविरुद्धमतम्। एके शब्दालङ्कारस्य प्राधान्यम्, अपरे अर्थालङ्कारस्य प्राधान्यं स्वीकुर्वन्ति। भामहस्य पश्चाद्वर्ती वक्रोक्तिजीवितकारः कुन्तकोऽप्युल्लिखितवान् विरोधवार्ताम्। केषाञ्चित् मतं कविकौशल कल्पित कमनीयातिशयः शब्द एव केवलं काव्यम् इति, केषाञ्चित् वाच्यमेव रचना वैचित्र्य चमत्कारकारी काव्यम् इति। आचार्य भामहेन मतद्वयेपि एकाङ्गिता अतिवादिता चानुभूता। अतः स स्पष्टमेव उद्घोषितवान् शब्दाभिधेया अलङ्कार भेदाद् इष्टं द्वयं तु न। साभिप्रायोऽत्र नः इति पदप्रयोगः। अनेन अस्मत्पक्षः समन्वयपरः एव ग्राह्यः श्रेष्ठः इति प्रतिपादयति भामः। अतः शब्दार्थौ सहितौ काव्यम् इत्यनेन वाक्येन प्रतिपाद्यते यत् काव्ये शब्दार्थालङ्कारयोः साहित्यं समप्राधान्यम् इष्टम् इति। ततो भामः प्रतिपादितं काव्यलक्षणं किमिति जिज्ञासाम् आचार्य शर्म महोदयो वक्ति। वक्राभिधेय शब्दोक्तिरिष्टा वाचाम् अलङ्कृतिः इति भामः सम्मतं काव्यलक्षणम्। अस्मद्गुरवः प्रोफेसर अमरनाथ पाण्डे महोदया भामः कृतं शब्दार्थौ सहितो काव्यम् इति काव्यलक्षणं साधु मन्यन्ते। नात्र काचिद् विसङ्गतिः इत्येषा अभिप्रायः। ते अस्मिन् विषये विमृशन्ति। भामहेन यत् काव्यलक्षणं कृतं तत्तु काव्यशास्त्रिणां न तु नाट्यशास्त्रिणां। शब्दार्थौ सहितौ काव्यम् इति भामहोक्तं काव्यलक्षणम्। अतः पूर्वं भामः शब्दालङ्कार अर्थालङ्कारञ्च परामृष्टवान्। अत्र काव्यलक्षणयोजनायां शब्दार्थौ इत्यस्य तात्पर्यं सालङ्कारौ शब्दार्थौ अस्ति। अतः कथमेवं वक्तुं युज्यते यदत्र लक्षणे काव्यस्य कोऽप्यवच्छेदको धर्मो न निर्दिष्टः। स्वीये काव्यालङ्कारे स पञ्चालङ्कारान् निर्दिशति। अनुप्रासः संयमको रूपकं दीपकोपमे इति वाचाम् अलङ्काराः पञ्चैवान्यैरुदाहृता। भरतमुनिना तु 4 एवालङ्काराः निर्दिष्टा। उपमा दीपकं चैव रूपकं यमकं तथा अलङ्कारास्तु विज्ञेयाश्चत्वारो नाटकाश्रयाः। अतो भामः कृतम् इदं काव्यलक्षणं शब्दार्थौ सहितो काव्यम् इत्येव समीचीनं, न अत्र अतिव्याप्तिदोषः। कयाचित् अन्यया क्लिष्टकल्पनया अलम्। भामहोत्थापितं सर्वं प्रकरणं साधु विविच्यैवं वक्तुं युज्यते यत् सालङ्कार शब्दार्थयोः सहभावं काव्यम् इति अभिमतम्। आचार्य भामः काव्यस्य भेदान् अपि प्रस्तौति। भामः एकस्याम् एव कारिकायां काव्यलक्षणं निर्दिश्य काव्यभेदान् अपि प्रदर्शयति। समग्रा कारिका अत्र प्रस्तूयते। शब्दार्थौ सहितौ काव्यं गद्यं पद्यं च तद्विधा संस्कृतं प्राकृतं चान्यद् अपभ्रंश इति त्रिधा। काव्यस्य 2 भेदौ गद्यं पद्यं च। पुनस्तस्य 3 भेदाः संस्कृतकाव्यं प्राकृतकाव्यम् अपभ्रंशकाव्यं च। अत्र वर्गीकरणस्य प्रथम आधारोऽस्ति छन्दः। छन्दसः सद्भावे काव्यं पद्यं भवति, छन्दसः च अभावे गद्यं भवति। पश्चाद्वर्ती काव्यादर्शकार आचार्यो दण्डी तृतीयमपि भेदम् उपन्यस्यति मिश्रकाव्यमिति। यत्र गद्यपद्योर्द्वयोः सद्भावः स्यात् सा रचना मिश्रकाव्यं चम्पूः इति। काव्यभेदस्य द्वितीय आधारोऽस्ति भाषा। तदानीन्तने काले 3 भाषासु रचना काव्यकर्म वा प्रचलति स्म। संस्कृते प्राकृते अपभ्रंशे च। यस्याम् अपि भाषायां कविः वाञ्छति तस्यामेव तस्याभिव्यक्तिः कवित्वम् उपैति स्म। यदि कोऽपि कविः
त्रिस्तु भाषासु सामर्थ्यवान् स तासां मिश्रणेनापि काव्यं कर्तुं प्रभवति। दण्डी भाषा मिश्रणम् अपि मन्यते। आचार्य कवि राजशेखरः कर्पूरमञ्जरी षट्के काव्यस्य भाषागतं भेदं नानुमन्यते। तत्र स स्पष्टमेव स्वाभिमतं प्रकटयति। उक्तिविशेषं कव्यं भाषा जा होदु सा होदु, अर्थात उक्तिविशेषं काव्यं भाषा या भवतु सा भवतु इति। आचार्य भामह पुनरपि काव्यं विभजते। वृत्तदेवादिचरितशंसी चोत्पाद्य वस्तु च कलाशास्त्राश्रयं चेति चतुर्धा भिद्यते पुनः। सर्गबन्धोऽभिनयार्थं तथैवाख्यायिका कथे अनिबद्धं च काव्यादि तत्पुनः पंचधोच्यते। काव्ये प्रतिपादं विषयम् आश्रित्य तत्पुनः चतुर्धा भिद्यते। देवराजादेः इति वृत्तं कविकल्पितं वस्तुरूपं कलाविषयकं शास्त्रविषयकम्। एतत् काव्यं पुनरपि पंचधा विधानम् आश्रित्य भिद्यते। सर्गबन्धः अर्थात् महाकाव्यम्, अभिनयार्थम् अर्थात् रूपकम्, आख्यायिका कथा, अनिबद्धम् अर्थात मुक्तकम। एवं भामह सम्मतान् काव्यभेदान् सन्ति एतान्। छन्दसो अभावात् सद्भावाच्च द्वौ भेदौ, गद्यं पद्यं च। भाषाश्रयेण त्रयः भेदाः, संस्कृतं प्राकृतम् अपभ्रंशं च। विषयानुरोधतश्चत्वारो भेदा, ख्यातेति वृत्तम्, उत्पाद्यम् अर्थात कविकल्पितं, कलाविषयकं शास्त्रविषयकं च। स्वरूप विधानानुसारेण पंचभेदाः, सर्गबन्धः अर्थात महाकाव्यं, रूपकम् अर्थात नाट्यादीनि, आख्यायिका कथा, अनिबद्धम् अर्थात मुक्तकम्। स्वरूप विधानानुसारेण ये पंचभेदाः कृताः काव्यस्य, तेषु एव अन्येषां वर्गीकृतानां गद्यपद्यादीनां सन्निवेशात् काव्यालङ्कारकारः सर्गबन्धादीनाम् एव लक्षणम् उदाहरणं च प्रस्तौति, न इतरेषाम्। तत्र प्रथमं तावत् सर्गबन्धः महाकाव्यं। काव्येषु महत्वात् सर्गबन्धः महाकाव्यं भेदेषु प्राथम्यं भजते। अत आचार्य भामहः सर्वप्रथमं सर्गबन्धस्य महाकाव्यस्य लक्षणं वितनोति। सर्गबन्धो महाकाव्यं महतां च महच्चयत्, अग्राम्य शब्दमर्थ्यं च सालङ्कारं सदाश्रयं, मंत्रदूत प्रयाणादि नायकान्भ्युदयैश्च यत् पंचभिः सन्धिभिर्युक्तं नातिव्याख्येय मृद्धिमत्, चतुर्वर्गाभिधानेऽपि भूयसार्थोपदेशकृत् युक्तं लोकस्वभावेन रसैश्च सकलैः पृथक्। नायकं प्रागुपन्यस्य वंशवीर्यश्रुतादिभिः न तस्यैव वधं ब्रूयाद् अन्योत्कर्षाभिधित्सया। यदि काव्यशरीरस्य न स व्यापित एष्यते न चाभ्युदय भाक्तस्तस्य मुधादो ग्रहणं स्तवे। सर्गबन्धो महाकाव्यम् उच्यते। तत्तु महतां चरितसम्बद्धं महदाकारं भवति। तस्मिन् ग्राम्यशब्दानाम् अभावोऽपि स्यात्। तदर्थसौष्ठव सम्पन्नम् अलङ्कारयुतं सत्पुरुषाश्रितं भवेत्। तत्र मन्त्रणा दूतसम्प्रेषणम् अभियानं युद्धो नायकस्य अभ्युदयादि विषया वर्ण्यन्ते। महाकाव्यं पंचसन्धिसमन्वितम् अनतिव्याख्येयं समृद्धिसम्पन्नं निर्मातव्यम्। कृते सति चतुर्वर्ग प्रतिपादने तस्मिन् प्राधान्यं स्यात् अर्थनिरूपणस्यैव। तल्लौकिकाचारैः रसैश्चाखिलैः सम्पन्नं भवति। सद्वर्षवर्णनेन गुणप्रख्यापनेन च प्रथमं नायकं समुपन्यस्तं विधाय अन्यस्य कस्यचित् प्रतिनायकस्य वा उत्कर्षं प्रदर्शयितुं तस्य वधं कुर्यात्। यदि महाकाव्ये तथाविधस्य नायकस्य व्यापकत्वं नाभीष्टम् अथ च तस्याभ्युदय प्रदर्शनं नेष्टं, तदा तस्य अत्र ग्रहणम् अर्थात् नायकत्वप्रदानं गुणाख्यानं च काव्यस्यादौ नैव करणीयम्। प्रथमं लक्ष्यं वस्तु ततो लक्षणम् इति सिद्धान्तः। यथा लब्धसत्ताकस्य पूर्वतो विद्यमानस्य गोपदार्थस्य लक्ष्यस्य लक्षणम् आचार्यैः कृतं, तथैव दृष्टमहाकाव्य एवाचार्य भामहो महाकाव्यस्य लक्षणं कृतवान्। महाकाव्यस्यादिलक्षणकृत भामहः मन्ये तस्य समक्षं किमपि महाकाव्यम् अथवा रामायण महाभारतादीनि महाकाव्यान्यासन्। तानि बहुधा अनुशील्यैव भामहो महाकाव्यलक्षणं कृतवान्। मितपदं सारगर्भितं चेदं लक्षणं परिवर्तिभिः दण्डविश्वनाथप्रभृतिभिः आचार्यैः एतल्लक्षणम् अनुसृत्यैव सविस्तरं लक्षणं प्रतिपादितं। यत् तत्त्वम् अभिव्यक्तं कर्तुं भामहेन पदमेकं प्रयुक्तं
तमेवार्थं प्रकाशयितुम् अन्यैः आचार्यैः कारिता दीर्घा भामह कृतं महाकाव्यलक्षणं प्राचीनतमं संक्षिप्तञ्च इदं लक्षणम् उपजीव्य कृतं महाकाव्यलक्षणं दण्डिना विश्वनाथेन च दीर्घतरं। भामह कृते लक्षणे अधुनापि स्वकीयेन वैशिष्ट्येन अन्यानि महाकाव्यलक्षणानि समतिक्रामति। नास्मिन् लक्षणे रूढिबद्धता नापि संकीर्णता। महाकाव्यलक्षणे भामहो महाकाव्यस्य याः विशेषताः समुल्लिखति ताः क्रमशो बन्धेनाकारेण नायकेन अभिव्यञ्जनया वर्ण्यविषयेन रचनाविधानेन औचित्येन आस्वाद्यत्वेन च सम्बध्यते। भामह कृते अस्मिन् लक्षणे महाकाव्यस्य सर्गसंख्या नियमो न निर्दिष्टः, केवलं महत् इत्युक्त्वा तस्याकारः संकेतितः। नायकस्य विषये भामहस्य नास्ति काचित् आग्रहविशेषः, केवलं तत्र नायकस्य सच्चारित्र्यम् एव निर्दिष्टं। स देववर्गतो भवेत्, त्रिवर्णतो वा भवेत् इत्येतत् किमपि नोक्तम्। अतो अधुनातनां महाकाव्यानां नायकसन्दर्भे तस्य एतत् कथनं सर्वथा प्रासङ्गिकं वर्तते। सन्धीनां प्रयोगो रूपकेषु भरतमुनिना निर्दिष्टः, किन्तु महाकाव्यस्यापि साधुव्यस्तुव्यवस्थापनाय सन्धिसन्निवेशः करणीय इति भामहस्य मतम् उचितम् एव। महाकाव्यस्यानतिव्याख्येयत्वप्रतिपाद्य महाभामहेन तत्राभिव्यञ्जनापक्षं दृढं स्थापितं। यदि महाकाव्यमपि व्याख्येयं भविष्यति तदा काव्यशास्त्रयोः किम् अन्तरं स्यात्? अनेन क्लिष्टत्वदोषं निषिध्य प्रसादगुणस्याधानं कर्तुं सङ्केतितम्। अन्यच्चापि महत्त्वपूर्णं तथ्यं तत्र निबद्धं यन्महाकाव्ये समेषां रसानाम् असङ्कीर्णा व्याप्तिः स्यात्। भामः स्वयं अलङ्कारसमर्थकः आसीत्, किन्तु महाकाव्ये रससन्निवेशस्य अयं दृढाग्रहः रसः काव्यस्य प्राणभूतः इति मतं विशदयति। भामहस्य काले रसस्य प्रतिष्ठा नाट्ये आसीत्, दृश्यकाव्ये एव। श्रव्यकाव्यस्य प्राणभूतं तत्त्वं गवेषणाया विषय आसीत्। भामहस्यैतद् रसविषयकं चिन्तनं मौलिकं त्वासीदेव रसवादिनां संजीवनम् अपि अभवत्। महाकाव्यं लोकस्वभावेन युक्तं स्यात् इति उक्त्वा भामहेन काव्यस्य अन्यद् अपि एकं विशिष्टं तत्त्वं प्रकटितं। महाकाव्यं लोकधर्मी भवितव्यम्। अत्र लोकस्वभावः केवलं लौकिकाचारव्यवहाराणां बोधको नास्ति, अपितु तस्य तत्त्वस्य व्यञ्जकोऽस्ति यत् परिवर्तिभिः आचार्यैः औचित्यम् इति स्वीकृतं। यतो हि लोकस्वभावस्य पालनम् एव औचित्यम्। एवं महाकाव्यं लक्षयता आचार्यभामहेन एतद्विषयकं स्वीयं मौलिकं व्यापकं च चिन्तनं सूचितम्। एतत् महाकाव्यलक्षणं तु तस्य सूक्ष्मस्य काव्यतत्त्वदर्शनस्य परिणामरमणीयं फलम् इति। द्वितीयो भेदः काव्यस्य अभिनयार्थम्। इदानीं क्रमप्राप्तम् अभिनयार्थकाव्यं प्रस्तौति आचार्यभामः। नाटकं द्विपदी शम्या रासकस्कन्धकादि यत् उक्तं तदभिनयार्थम् उक्तो अन्यैस्तस्य विस्तरः। अभिनेयम् अर्थम् इति अभिनयार्थम्, अर्थम् इति वस्तु, यत्र वस्तु अभिनेयं भवति। भरतमुनिप्रभृतयो नाट्यशास्त्रविदो यदृश्यकाव्यं रूपकम् इति भणन्ति तदेव आचार्यभामहो अभिनयार्थम् इति ब्रवीति। भामहो अत्र केषाञ्चित् अभिनयार्थानां रूपकाणां केवलं नामोल्लेखं कुरुते। तद्यथा नाटकं द्विपदी शम्या रासकः स्कन्धकश्च। अभिनयार्थस्य केवलम् एते पञ्चभेदा निर्दिष्टा, अन्यैस्तस्य विस्तरः उक्तः इति अभिधाय स विवरणाद् विरमति। अन्यैः इति पदेन भरतमुनिप्रभृतयो नाट्यशास्त्रिणो अभिप्रेता। भामहो येषां पञ्चाभिनेयार्थानाम् उल्लेखं कृतवान् तेषु नाटकरासकौ तु प्रसिद्धौ, किन्तु द्विपदी शम्या स्कन्धकानां लक्षणानि न प्राप्यन्ते। मन्ये भामहस्य काले ते प्रसिद्धाः स्युः। परिवर्तिकाले तेषां लक्षणानि विलुप्तानि भवेयुर्नाम एते भेदा लोकनाट्यानां गीतिनाट्यानां वा। दशरूपकारो
रसाश्रितानां नाटकप्रकरणादि 10 रूपकानां विवरणं प्रस्तुतवान्। तस्य वृत्तिकारो अवलोककृत धनिको अन्येषामपि भेदानाम् उल्लेखं विहितवान्। यथा डोम्बी श्रीगदितं भाणो भाणी प्रस्थानरासकाः काव्यं च सप्तनृत्यस्य भेदास्युस्तेऽपि भाणवत्। काव्यशास्त्रं निरूपयता भामहेन अभिनयार्थं निरूपणम् अनभीष्टम् इति अलम्। इदानीं गद्यकाव्यस्य भेदाः। तत्र प्रथमम् आख्यायिका प्रस्तूयते। महाकाव्यम् अभिनयार्थं च निरूप्य भामह इदानीं गद्यकाव्यभेदविशिष्टाम् आख्यायिकां निरूपयति। संस्कृतानाकुलश्रव्यशब्दार्थपदवृत्तिना गद्येन युक्तोदात्तार्था सोच्छ्वासाख्यायिका मता। वृत्तमाख्यायते यस्यां नायकेन स्वचेष्टितं वक्त्रं चापरवक्त्रञ्च काले भाव्यर्थशंसि च कवेरभिप्रायकृतैः कथनैः कैश्चिद् अंकिता कन्याहरणसंग्राम विप्रलम्भोदयान्विता। संस्कृतगद्येन विनिर्मिता सा रचना आख्यायिका इति भण्यते, यस्याः शब्दाः अर्थाः समासाश्च अक्लिष्टाः श्रव्याश्च भवेयुः, यस्या विषये उदात्तः स्यात् अपि च यो उच्छ्वासे निबद्धः स्यात्। आख्यायिकायां नायको जीवने घटितं स्वकीयं वृत्तं चरितं वा स्वयम् आख्याति। यथा कालं भाविघटनानां सूचना वक्त्रैश्चापरवक्त्रैश्च छन्दोभिः दीयते। सा आख्यायिका कवेभिप्रायविशिष्टैः कथनैः क्वचित् क्वचित् अंकिता भवेद् अपि चेयं कन्याहरण युद्ध वियोग अभ्युदयैश्च समन्विता स्यात्। अत्र भामहेन आख्यायिकायाः लक्षणं निबद्धम्। आख्यायिका संस्कृतमयी गद्यरचना भवति। अनेन अत्र संस्कृतातिरिक्तानां भाषाणां प्रयोगो निषिद्धः। गद्ये समासा भवन्तु अर्थात् समस्तपदानां प्रयोगः स्यात्, किन्तु समासबन्धेषु अनाकुलैः अक्लिष्टैः स्पष्टैर्वा शब्दैरर्थावबोधो भवेत्। अर्थात् तत्र सत्यपि समासे क्लिष्टत्वदोषो न स्यात्। आख्यायिकायां यो अर्थो वस्तु स उदात्तः प्रख्यातः स्यात्। प्रख्यातम् इतिहासप्रसिद्धं वस्तु समुदारप्रभावं स्यात्। आख्यायिकायाः विभाजनम् उच्छ्वास इति कथ्यते। आख्यायिकायाः नायकः स्वयम् आख्याति निजं वृत्तं जीवने घटितं स्वकं चरितं। नायको अपि इतिहासप्रसिद्धो अतो वृत्तम् अपि प्रख्यातं सर्वविदितं स्यात्। तद्वृत्तं कल्पितं न चात्मश्लाघापूर्णं। वक्त्रम् अपरवक्त्रं च प्रयुक्तं तत्र भाविघटनासूचकम्। आख्यायिकायां कविः क्वचित् क्वचित् अभिप्रायविशिष्टं कथनं निबध्नाति, येन ज्ञायते तस्य कवेर्वैशिष्ट्यम्। आख्यायिकायां कन्याहरणं, युद्धं, बान्धवानां प्रेमिजनानां वा वियोगम्, अभ्युदयमपि कविः सन्निवेशयति। अपरो भेदः कथा। आख्यायिकायाः निरूपणानन्तरं भामहः कथायाः स्वरूपं लक्षयति। न वक्त्रापरवक्त्राभ्यां युक्तानोच्छ्वासवत्यपि संस्कृता चेष्टा कथा अपभ्रंश भाग तथा अन्यैः स्वचरितं तस्यां नायकेन तु नोच्यते। स्वगुणाविष्कृतिं कुर्याद् अभिजातः कथं जनः। या संस्कृतेन असंस्कृतेन अर्थात् प्राकृतेन अपभ्रंशेन वा रचिता वक्त्रापरवक्त्र छन्दो विरहिता उच्छ्वासेषु अभिभक्ताः सा कथा इति प्रोच्यते। कथायां नायकः स्वीयं चरितं स्वमुखात् नाख्याति, अपितु कोऽपि अन्यो वर्णयति। अभिजातो जनः कथं निजगुणान् स्वयं आख्यातु। अत्र संक्षिप्तं खलु भामहोक्तं कथास्वरूपम्। अत्र किमपि विमृश्यते। आख्यायिकावत् कथापि गद्यकाव्यस्य विशिष्टो भेदः। मन्ये भामह समक्षम् आख्यायिकाग्रन्थाः कथाग्रन्थाश्चासन्। तान् आलोच्य एव स तयोर्लक्षणम् उट्टङ्कितवान्। श्रूयन्ते च वासवदत्ता, सुमनोत्तरा, भैमरथी इत्याख्यायिकाग्रन्थाः। बृहत्कथादयश्च कथाग्रन्थाः। भामहोक्तकथाख्यायिकयोर्लक्षणगतं विवरणम् अत्र तुलनात्मकम् अधः प्रदर्श्यते। आख्यायिका संस्कृते नैव रचिता भवति। कथा संस्कृत प्राकृत अपभ्रंशेषु कयाचिदपि भाषया रचिता भवति। आख्यायिकायां वक्त्रापरवक्त्र
छन्दः भवति, कथायां वक्त्रापरवक्त्र छन्दः न भवति, कथा उच्छ्वासेषु विभक्ता भवति, कथा उच्छ्वासेषु अविभक्ता भवति, कथा आख्यायिकायां नायकेन स्वचरितवर्णनं क्रियते, कथायाम् अन्येन केनापि नायकस्य चरितवर्णनं क्रियते, कथाख्यायिकयोर् एतदन्तरं तु स्थूलं महत्वहीनं च, अतएव दण्डिना कथाख्यायिका विषये स्पष्टमेवोक्तं जातिरेका संज्ञा द्वयाङ्किता। महाकविना बाणभट्टेन द्वे गद्यकाव्ये विरचिते, तत्रैका कथा अपरा च आख्यायिका। कादम्बरीति कथा, हर्षचरितम् इति आख्यायिका। अनयोः द्वयोः अपि अनुशीलनेन कथा आख्यायिकयोर्मध्ये तात्विकम् अंतरम् एवं आख्यातुं शक्यते। कथायां काल्पनिकं वस्तु कविकल्पितम् उत्पाद्यं वा भवति, आख्यायिकायां प्रख्यातं वस्तु इतिहास प्रसिद्धम् इति भवति। कथा प्रायेण अन्तर्विभाजनं नार्हति, आख्यायिका उच्छ्वासैर्विभजते। कथायां कथारम्भे आर्या प्रयुक्ता स्यात्, आख्यायिकायाम् आर्या वक्त्रापरवक्त्रे छन्दांसि प्रयुज्यन्ते। कथायाः निर्माणे भाषायाः नियमो नास्ति, आख्यायिका संस्कृतेन निबद्धा भवति। कथायां कथनविषये न कोऽपि नियमः, आख्यायिकायां नायकः प्रायशः स्वमुखेन निजं चरितम् आख्याति, किन्तु नायं दृढनियमः। उदाहरणम् अत्र कथायाः कादम्बरी, आख्यायिकायाः हर्षचरितम् इति। आचार्य भामह एव प्रथमः कथा आख्यायिका लक्षण निरूपकः। तेन यल्लक्षणं कृतं भवेन्नाम तत्र काचिन् न्यूनता स्यात्। अत्र एकैव विसङ्गतिर्लक्ष्यते यत् स कथायां लक्षण निरूपणे कथयति तस्यां नायकेन तु स्वचरितं नोच्यते। अभिजातो जनः स्वगुणावष्कृतिं कथं कुर्यात्? एतत् कथनं तु तत्र आख्यायिका पक्षे अधिकतरं न्याय्यं भवेत्। तृतीयः भेदः अस्ति अनिबद्धं काव्यम। भामह काव्यभेदे अनिबद्धम अर्थात मुक्तक काव्यम अपि गणयति। अनिबद्धम पुनर्गाथा श्लोकमात्रादि तत् पुनः युक्तं वक्र स्वभावोक्त्या सर्वमेवैतदिश्यते। गाथा मात्रं श्लोकमात्रं चानिबद्धं काव्यम उच्यते। गाथा प्राकृते गाहा इति भवति प्राकृत पद्यम, श्लोको भवति संस्कृत पद्यम। अनिबद्धं काव्यमेव मुक्तकम इति उच्यते। अस्मिन् प्रसंगे भामहो ब्रवीति यदेतानि काव्यानि पुनः वक्रोक्त्या स्वभावोक्त्या संयुतानि स्युः, अर्थात सर्वेषु काव्येषु वक्रोक्तेः स्वभावोक्तेश्च सद्भावो भवेदेव। अनिबद्धं नाम तत्काव्यं भवति यत्र प्रबन्धात्मकता नास्ति, गाथा श्लोकश्च स्वतन्त्रो अन्यनिरपेक्षः। प्रबन्धकाव्येषु रसास्वादनार्थं पूर्वापर ज्ञानम् आवश्यकं, किन्तु अनिबद्धम अर्थात मुक्तकम स्वस्मिन्नेव पूर्णं भवति। मुक्तक विषये लोचनकारो अभिनवगुप्तः प्राह, पूर्वापर निरपेक्षेणापि हि येन रसचर्वणा क्रियते तदेव मुक्तकम्। एवं हि प्रबंध काव्येष्वपि मुक्तकानां सद्भावो भवितुम् अर्हति। उदाहरणं गाहा सप्तशती अर्थात गाथा सप्तशती हाल संकलिता वर्तते, तथा च अमरुशतकम् अमरुक कवि विरचितम् उपलभ्यते। काव्यस्य ये वैदर्भ गौडयोर्भेदः उक्तः तं भेदं प्रस्तौति आचार्य भामह। काव्यस्य भेद निरूपण प्रसंगे आचार्य भामहेन वैदर्भ काव्यं गौड काव्यं चेति कस्यचिद् अन्यस्यापि मतभेदस्य प्रसंग उत्थापितः। एतद्विषये सविस्तरं परामर्शति स। तद्यथा वैदर्भ मन्यदस्तीति मन्यते सुधियो परे, तदेव च किलज्जायः सदर्थम् अपि नापरम्। गौडीयम् इदमेतत्तु वैदर्भमिति किं पृथक्, गतानुगतिक न्यायान् नानाख्यायमभेदसाम् नानुचाश्मकवंशादि वैदर्भमिति कथ्यते। कामं तथास्तु प्रायेण संज्ञेच्छातो विधीयते। अपुष्टार्थम् अवक्रोक्ति प्रसन्नं ऋजुकोमलं, भिन्नं गेयमिवेदं तु केवलं श्रुतिपेशलम्। अलङ्कारवदग्राम्यम् अर्थ्यं न्याय्यम् अनाकुलं, गौडीयम् अपि साधियो वैदर्भम इति नान्यथा। न नितान्तादिमात्रेण जायते चारुता गिरां, वक्राभिधेय शब्दोक्ति हृष्टा वाचाम अलंकृतिः। केचन विद्वांसः काव्यस्य अन्यभेदं वैदर्भम इति मन्यते। तेषाम् आग्रहोऽस्ति यद् वैदर्भमेव श्रेष्ठं काव्यम्, अर्थसौष्ठवसम्पन्नमपि नान्यत्।
इदं वैदर्भम इदं च गौडीयं किमेतत् पार्थक्यं संभाव्यते भवतु नाम गतानुगतिकत्वाद् अविवेकधिय एवं अभिधातुं शक्नुवन्ति। अश्मकवंशादि काव्यं वैदर्भम इति उच्यते। का हानिरत्र? संज्ञा अर्थात नामकरणं तु यादृच्छिकी भवति। यतो हि संज्ञया नाम्ना सहार्थस्य प्रायः संबंध विशेषो न भवति। अर्थगांभीर्यहीनं वक्रोक्तिरहितं प्रसन्नं सरलं कोमलं च वैदर्भकाव्यं सत्काव्याद् भिन्नं संगीतसन्निभं केवलं श्रुतिमधुरं मतं। सालंकारं ग्राम्यत्वरहितम् अर्थम् औचित्ययुतं क्लिष्टत्वदोषहीनं गौडीयमपि वरं न तु गुणैरेभिर्विहीनं वैदर्भं केवलं नितान्तसुन्दरम् इति वारं वारं कथनमात्रेणैव वाचः सौन्दर्यं नाप्नुवन्ति काव्यं शोभनं न भवति। अपितु वक्रशब्दार्थयो प्रयोगः अर्थात् वचो व्यंग्यभंगी वाचां सौंदर्यं निष्पादयति। वक्रोक्तिरेव काव्य सौंदर्यस्य हेतुः। साहित्ये प्रायो रीतिचर्चा प्रसंगे वैदर्भ गौडीय मार्गयोः ग्रहणं क्रियते। किन्तत्र भामहस्य अन्यदेव अभिमतं। स वैदर्भं काव्यं गौडं काव्यम् इति काव्यस्य भेदद्वयम् उल्लिखति। परिवर्तिभिः एतौ भेदौ नानुमतौ। वैदर्भ गौड मार्गौ रीति विषयतांगतौ। भामहस्य अनेन उल्लेखेन प्रतीयते यत् तदानीम् एतौ द्वा अपि काव्यभेदौ प्रचलितौ आस्ताम्। न केवलं प्रचलितौ अपितु तयोर्मध्ये क उत्तमः क श्रेष्ठः वेत्यधिकृत्य विवाद अपि आसीत्। अतएव भामहो विवादम् इमम् अधिकृत्य स्वकं मतम् अपि प्रकटितवान् निष्कर्षं च प्रतिपादितवान्। अस्मिन्नेव क्रमे स वैदर्भमार्गीयकाव्यस्य गौडमार्गीयकाव्यस्य च वैशिष्ट्यमपि निरूपितवान्। भामहेन उल्लिखितम् अश्मकवंश काव्यम् इदानीं नोपलभ्यते, किन्तु भामहस्य काले तु आसीदेव। रघुवंशमहाकाव्यं वद इदं काव्यम् अश्मकवंशीयस्य कस्यापि राज्ञश्चरितं भवितुम् अर्हति। अश्मकदेशस्तु प्राचीनकाले विदर्भस्य दक्षिणे भागे किमपि राज्यम् आसीत्। काव्यविषयकं भामहस्य मतं ध्यातव्यम्। वैदर्भकाव्ये समुल्लिखिताः गुणाः सङ्गीतेऽपि भवन्ति। ततः काव्यसङ्गीतयोः को भेदः? तत्र भेदकतत्त्वम् अस्ति अर्थगाम्भीर्यं वक्रोक्तिश्च। यदीमौ द्वौ गुणौ न भवतः तदा काव्यं सत्काव्यं नास्ति। वक्रशब्दार्थयोः सन्निवेश एव वाचः सौन्दर्यम्। वक्राभिधेय शब्दोक्तिः इष्टा वाचाम् अलङ्कृतिः इत्युक्तिं भामह कृतं काव्यलक्षणम् इति केचन विद्वांसः स्वीकुर्वन्ति। अस्मिन् पाठ्यांशे भामह कृतं काव्यालङ्कारम् अधिकृत्य काव्यस्य लक्षणं, काव्यस्य भेदाः तदानीन्तना अपि वैदर्भ गौडीय भेदाः समुल्लिखिताः। काव्यस्य किं लक्षणं वर्तते एतद् विषये भामहो वक्ति शब्दार्थौ सहितो काव्यम्। एतत्तु अत्यन्तं संक्षिप्तं लक्षणं वर्तते। भामह काव्यशास्त्रस्य प्रथम आचार्यः। तस्य समक्षं मन्ये कालिदासादीनां काव्यानि आसन्। तानि काव्यानि दृष्ट्वा स स्वलक्षणं निर्मितवान्। केचन आचार्याः ब्रुवन्ति यत् अस्मिन् लक्षणे अतिव्याप्तिदोषो वर्तते, किन्तु केचन आचार्याः समीहन्ते यत् अतः पूर्वं सालंकारो इति पदं भामहेन विन्यस्तम्, अतः सालंकारो शब्दार्थौ सहितो काव्यम् इति भामहेन लक्षणं मतम्। पुनः भामहः काव्यस्य भेदान् प्रदर्शितवान्। गद्यं पद्यम् इति द्विधा काव्यं निर्वर्ण्य स गद्यकाव्यस्य कथा आख्यायिकेति
द्वौ भेदौ प्रदर्शितौ। अतः परं स आकारदृष्ट्या अपि काव्यस्य भेदं करोति। पद्यकाव्यस्य महाकाव्यम् इति भेदं कृत्वा स महाकाव्यस्य लक्षणम् अपि विदधाति। मन्ये महाकाव्यस्य एतत् प्रथमं लक्षणं। यथा गंगा गोमुखात् स्वल्परूपा निःसरति, अग्रे प्रसरति, ततो बृहदाकारं धारयति, एवमेव भामहेन प्रवर्तितं काव्यलक्षणं, प्रवर्तिताः काव्यभेदाः परवर्तिभिः आचार्यैः बृहदीकृता, किन्तु सूत्रधारस्तु भामह एव। अत्र भामहः तदानीन्तनौ काव्यस्य द्वौ भेदौ अपि प्रदर्शितवान्, वैदर्भ काव्यं गौडीय काव्यं च। पश्चाद्वर्तिभिः आचार्यैः वैदर्भं गौडं च रीति विषये उपन्यस्तं, न तु काव्यभेद विषये। आचार्य भामहः काव्यस्य द्वे तत्वे अत्यन्तम् आवश्यके मन्यते, यत् अर्थगाम्भीर्यं भवेत्, वक्रोक्तिः अपि भवेत्। अर्थगाम्भीर्य वक्रोक्तियुतं काव्यम् एव सत्काव्यम् इति भामह मतम्। प्रियाः छात्राः, अस्मिन् पाठ्यांशे भामह निरूपितं काव्यस्य यानि तत्त्वानि निरूपितानि तानि भवद्भिः एकाग्रचित्तेन श्रुतम्। एतदर्थम् अहं भवतः प्रति धन्यवादं विज्ञापयामि।